कृष्णा परब्रह्मणे नमः ब्रह्मणे नमः अध श्रीमद्भगवद्गीता त्रयोदशोऽध्यायः त्रयोदशोऽध्यायः क्षेत्रक्षेत्रज्ञा विभागयोगः श्रीभगवानुवाच इदं शरीरं कौन्तेया क्षेत्रमिति अभिधीयते, अभिधीयते एतत् एतत, यो वेत्ति तं प्राहुः क्षेत्रज्ञा इति तद्विधा इदं शरीरं कौन्तेय क्षेत्रमित्यभिधीयते एतत् यो वेत्ति तं प्राहुः क्षेत्रज्ञ इति तद्विदः क्षेत्रज्ञञ्चापि मां विद्धि सर्वक्षेत्रेषु भारत क्षेत्रक्षेत्रज्ञयोः ज्ञानम् यत्तत् ज्ञानम् मतं मम क्षेत्रज्ञञ्चापि मां विद्धि सर्वक्षेत्रेषु भारत क्षेत्रक्षेत्रज्ञयोर्ज्ञानं ज्या यत्तद् मतं मम तत्क्षेत्रं यच्च यादृक् यद्विकारी द्विकारी यतश्च यत् सचयो सचयो यत्प्रभावश्च प्रभावश्च तत्समासेन मे शृणु यच्च यादृक् च यद्विकार्यतश्च यत् सचयो यत्प्रभावश्च तत्समासेन मे शृणु ऋषिभिः बहुधा गीतम् छन्दोभिः विविधैः पृथक् ब्रह्मसूत्र पदैश्चैव हेतुमद्भिः विनिश्चितैः ऋषिभिर्बहुधा गीतं छिन्दोभिर्विविधैः पृथक् ब्रह्मसूत्रपदैश्चैव

सुखं दुःखं सङ्घातः चेतनाधृतिः एतत्क्षेत्रम् समासेन सविकारम् उदाहृतम् इच्छाद्वेषः सुखं दुःखं सङ्घातश्चेतनाद्धृतिः एतत्क्षेत्रं समासेन सविकारमुदाहृतम् अमानित्वम् अदम्भित्वम् अहिंसा क्षान्तिः आर्जवम् आचार्या उपासनम् उपासनं शौचम् स्थैर्यम् आत्मविनिग्रहः विनिग्रहः अमानित्वम् अदम्भित्वम् अहिंसा क्षान्तिरार्जवम् आचार्योपासनं शौचं स्थैर्यम् आत्मविनिग्रहः इन्द्रियार्धेषु वैराग्यं, वैराग्यं। अनहङ्कार च जन्ममृत्यो मृत्यो जरा व्याधिव्याधि दुःखदोषोष अणुदर्शनम् इन्द्रियार्धेषु वैराग्यम् अनहङ्कार एव च जन्ममृत्युजरा व्याधि दुःखदोषानुदर्शनम् असक्तिः अनभिश्वङ्गः पुत्रदारा गृहादिषु नित्यम् च समचित्तत्वम् इष्टानिष्टा ष्टा उपपत्तिषु असक्तिहीयनभिष्वङ्गः पुत्रदारगृहादिषु नित्यम् च समचित्तत्वम् इष्टानिष्टोपपत्तिषु मयि च अनन्ययोगेन भक् देहि भक्तिहि अव्यभिचारिणी अव्यभिचारिणी विवक्ता विवक्ता देशा देशा सेवित्वम सेवित्वम आरतीहि आरतीहि जनसंसदी जनसंसदी मयि च भक्ति रव्यभिचारिणी विविक्तदेशसेवित्वम् अरतिर्जनसंसदि अध्यात्मज्ञानात् नित्यत्वं तत्त्वज्ञानार्ध दर्शनम् एतज्ज्ञानम् इति प्रोक् प्रोक्तम् अज्ञानम् अज्ञानम यदतोऽण्यधा अध्यात्मज्ञाननित्यत्वं तत्त्वज्ञानार्धदर्शनम् एतज्ज्ञानमिति प्रोक्तम् अज्ञानं यदतोऽण्यथा ज्ञेयं तत् प्रवक्ष्यामि यज्ञात्वा अमृतमश्नुते अनादि मत्परं ब्रह्मा न सत्तन्नासत् उच्यते ज्ञेयं यत्तत् प्रवक्ष्यामि यज्ञात्वा मृतमश्नुते अनादिमत्परं ब्रह्मा न सत्तन्नासदुच्यते सर्वतः पाणिपादम् तत् पाणिपादम् तत् सर्वतोक्षी शिरोमुखम् शिरोमुखम् सर्वतः सर्वतः श्रुतिमल्लोके मल्लोके सर्वम् आवृत्य तिष्ठतिवृत्य तिष्ठति सर्वतः पाणिपादं तत् सर्वतोक्षिशिरोमुखम् सर्वतः श्रुतिमल्लोके सर्वमावृत्य तिष्ठति सर्वेन्द्रिय सर्वेन्द्रिय विवर्जितं विवर्जितम् असक्

बिर भूता नाम, भूता नाम, अचरम, अचरम, चरमे चरमेव सूक्ष्म सूक्ष्म तदविज्ञेयं दूरस्तञ्च अन्तिके च तत् बहिरन्तश्च भूतानामचरं चरमेव च सूक्ष्मत्वात् तदविज्ञेयं दूरस्थं चान्तिके च तत् अविभक्ति

तञ्च भूतेषु विभक्तमिव च स्थितम् भूतभर्तृ च तज्ज्ञेयं ग्रसिष्णु प्रभविष्णुच ज्योतिषामपि ज्योतिषामपि तज्ज्योतिः ज्योतिः तमसः परमुच्यते ज्ञानं ज्ञेयम् ज्ञानं ज्ञेयम् हृदि सर्वस्य हृदि सर्वस्य विष्टितम् ज्योतिषामपि तज्ज्योतिः तमसः परमुच्यते ज्ञानं ज्ञेयं ज्ञानगम्यं हृदि सर्वस्य विष्ठितम् इति क्षेत्रम् क्षेत्रम् तथा ज्ञानम् ज्ञेयम् चोक्तम् समासतः मद्भक् भक्ता एतत् विज्ञाय एतत् विज्ञाया मद्भावाय भावाय उपपद्यते इति क्षेत्रं तथा ज्ञानं ज्ञेयं चोक्तं समासतः मद्भक्त तद्विज्ञाय मद्भावायोपपद्यते प्रकृतिं पुरुषं चैव विद्धि अनादिभावपि विकारांश्च गुणांश्चैव विद्धि, विद्धि, विद्धि प्रकृति संभवान, प्रकृति संभवान। प्रकृतिं पुरुषं चैव विद्धि अनादिवुभावपि विकारांश्च गुणांश्चैव विद्धिप्रकृतिसम्भवान् कार्यकारण कर्तृत्वे े प्रकृतिच्यच्य सुख दुखा सुख दुखा भोक्तृ भोक्तृ हेतु्य हेतु्यकर्तृ हेतु प्रकृतिच्य पुषसुख दुखा नाम पुरुशा हा, पुरुशा हा। प्रकृतिस्थो हि भुंक् प्रकृतिजान गुणा कारण

वुपदर्शनों मंता चा भरता भोक्ता महेश्वरा हा परमात्मे तिचा प्युक्ता परः देहेश्मिन वेति पुरुषं प्रकृतिं च कृति च गुणैः सह सह सर्वथा सर्वथा वर्तमानोऽपि समानोऽपि न स भूयोऽभिजायते भूयोऽभिजायते य एवम् पुरुषं प्रकृतिं च गुणैः सह सर्वधा वर्तमानोऽपि न भूयोऽभिजायते ध्यानेनात्मनि ध्याने पश्यन्ति केचित् केचित। आत्मानम् आत्मानम। आत्मना।, आत्मना अन्ये साङ्ख्येन

अन्येत्वेवम् अन्येत्वेवम् अजानन्तः जानन्तः श्रुत्वान्येभ्य श्रुत्वान्येभ्य तेपि चाति चाते तरन्त्येव मृत्युं श्रुतिपरायणाः परायणाः अन्ये श्रुत्वाण्येभ्य उपासते ते चाति मृत्युं श्रुतिपरायणाः यावत् यावत् सञ्जायते किञ्चित् जायते किञ्चित् सत्त्वं त्वं स्थावरजङ्गमं स्थावरजङ्गमं क्षेत्रक्षेत्रज्ञा क्षेत्रक्षेत्रज्ञा संयोगात् योगात् तद्विद्धि भरतर्षभा यावत् सञ्जायते किञ्चित् सत्वं स्थावरजङ्गमं क्षेत्रक्षेत्रज्ञसंयोगात् तद्विद्धि भरतर्षभा समं सर्वेषु समं सर्वेषु भूतेषु भूतेषु तिष्ठन्तं तिष्ठन्तं परमेश्वरं परमेश्वरं विनश्यत्सु विनश्यत्सु अविनश्यन्तं विनश्यन्तम् यः पश्यति सपश्यति सश्य सम सर्व भूतेषु तिठत पर विनश्य स विनश्यम यश्यति सश्यती समम् पश्यन् हि समम् पश्यन् हि सर्वत्र सर्वत्र समवस्थितम् अवस्थितम् नहि नास्ति नस्ति आत्मनात्मानम् आत्मनात्मानम् ततो याति परां गतिं गतिम् गतिम् समं पश्यन् हि सर्वत्र समवस्थितमीश्वरं न हि नस्त्यात्मनात्मानं ततो याति परां गतिम् प्रकृत्यैव च कर्माणि क्रियमाणानि मानि सर्वसः यः पश्यति पश्यति तथात्मानम् आत्मानम् अकर्तारम् कर्तारम् स पश्यति प्रकृत्यैव च कर्माणि क्रियमाणानि सर्वसः यः पश्यति अकर्तारं सपश्यति यदा भूता यदा भूता पृथग्भावम् पृथक् भावम् एकस्थम् एकस्थम अनुपश्यति अनुपश्यति तत एव च एव विस्तारं विस्तारं ब्रह्मा, ब्रह्मा सम्पद्यते सम्पद्यते तदा, तदा। यदा भूतपृथग्भावम् एकस्थम् अनुपश्यति तत एव च विस्तारं ब्रह्म तदा अनादित्वात् अनादित्वात् निर्गुणत्वात् गुणत्वात् परमात्मायम् परमात्मायम् अव्ययः व्ययः शरीरस्थोऽपि कौन्तेया न करोति न लिप्यते नादित्वात् निर्गुणत्वात् परमात्मायमव्ययः शरीरस्थोऽपि कौन्तेया न करोति न लिप्यते यथा सर्वगतं साक्ष्यात् साक्ष् आकाशम् आकाशम् नोपलिप्यते उपलिप्यते नो सर्वत्र सर्वत्र अवस्थितो देहे अवस्थितो देहे तथात्मा आत्मा नोपलिप्यते उपलिप्यते नो यथा सर्वगतं साक्ष्म्यात् आकाशं नोपलिप्यते सर्वत्रावस्थितो देहे तथात्मा नोपलिप्यते यथा प्रकाशयति यथा प्रकाशयति एकः रविहि क्षेत्रम क्षेत्री क्षेत्रम् क्षेत्री तथा प्रकाशयति प्रकाशयति भारत यदा यहा प्रकाशयत कृत्स्नं लोकम् इमं रविः क्षेत्रं क्षेत्री तथा कृत्स्नम् प्रकाशयति भारत क्षेत्रक्षेत्रज्ञयोः क्षेत्रक्षेत्रज्ञयोः एवम् एवम् अन्तरम् अन्तरं ज्ञानचक्षुषा ज्ञानचक्षुषा भूत प्रकृति भूत प्रकृति मोक्षंचा मोक्षंचा एव विदुहु एव विदुहु यान्ति ते परं क्षेत्र क्षेत्रज्ञयोरेवम अंतरं ज्ञानचक्षुषा भूत प्रकृति मोक्षंचा ये विदुर्यान्ति ते परम् श्रीमद्भगवद्गीतासु भगवद्गीतासु उपनिषत्सु उपनिषत्सु ब्रह्मविद्यायाम् विद्यायाम् योगशास्त्रे शास्त्रे श्रीकृष्णार्जुन कृष्णार्जुन संवादे क्षेत्रक्षेत्रज्ञ विभागयोगो नाम ो नाम त्रयोदशोऽध्यायः दशोऽध्याय ॐ मातृदेवो भव मातृदेवो भव ॐ पितृदेवो भव पितृदेवो भव ॐ आचार्यदेवो देवो भव आचार्यदेवो देवो भव ॐ श्रीकृष्ण श्रीकृष्ण परब्रह्मणे नमः ब्रह्मणे नमः सर्वं, सर्वं। श्रीकृष्णार्पणमस्तु श्रीकृष्णार्पणमस्तु जय श्रीमन्नारायण